गणनाथ सरस्वती रविशुक्र बृहस्पति पंचैतान् संस्मरे नित्यं वेदवाणी प्रवर्तयेत्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। नमो नमः। अद्य वयं ऋग्वेदस्य द्वितीयमण्डलस्य त्रयोदशसूक्तस्य नवममन्त्रं पठामः। मन्त्रमस्ति हरिः ओम्। शतं वा यस्य दशशाकमद्य एकस्य सृष्टौ यद्वचोदमाविथ अरज्यौ दस्युन् समुनाब्दवीतये सुप्राप्यो अभवसासयुक्त्यः। शतं वा यस्य दशशाकमद्य एकस्य सृष्टौ यद्वचोदमाविथ अरज्यौ दस्यून् समुनब्धवीतये सुप्राप्यो अभवसासयुक्त्यः। पदपाठं पश्यामः। शतं वा यस्य दश साकम् अद्यः एकस्य सृष्टौ यतः चोदम अविद अरज्यौ दस्यु सम उपन उपदभीतये सुप्रप्य अभवः स असि उक्त्यः। अस्य भाष्यं पश्यामः। हे इंद्र एकस्य एकाकिनः श्रेष्ठस्य वा यस्य ते सृष्टौ सुखनिमित्ते तदर्थं शतं दश शतानि हरयो वाहनतम्। हे इंद्र भवान् किमस्ति? भवान् श्रेष्ठमस्ति। अस्माकं कृते दश शतानि इत्युक्ते अयुतम् वाहन इत्यादिकं ददातु। अस्य वर्णनं कुत्र प्राप्यते? तो इंद्रो मायाभिः पुरूरूप ईयते युक्तार्हास्य हरय शतादशः। षष्ठं मण्डलस्य चत्वारिंशत्सूक्ते सूक्तस्य अष्टादशमन्त्रे अस्य वर्णनमस्ति। अपि च यश्च आयद्यः इत्युक्ते सर्वेषां सर्वदा उपजीव्यः न तस्येयं यं नाद्याद्वैनं नाद्यु इति ऐत्रेय ब्राह्मणस्य वचनमस्ति। यद्ध यश्च त्वं च इदं स्तोत्राणां प्रेरकं यजमानः अविध रक्षितवासि। हे इंद्रः त्वं युद्धे अस्मिन् अस्य यजमानस्य रक्षितवानसि। त्वम् अस्य रक्षसि, आप इसे रक्षा करिए। तथा च किंच यस्त्वम् अरज्यौ रज्जुवर्तिते बंधनागरे दस्यून् उपक्षयतन् दभीतये। दर्भी इति कस्य नाम? दभीतिर्नाम कश्चित् ऋषिः अस्ति। तस्य किं? तो यतस्त्वम् अरज्यौ रज्जुनिर्मिते, ऋषिः रज्जुनिर्मितबन्धागारे अस्ति, तस्य भवान् रक्षतु। दभीतिर्नाम कश्चित् ऋषिः तदर्थं समुपन हिंसितवानसि। किंच सुप्राप्य इत्युक्ते सुखेन सर्वैः रूपसरणीय अभवः। अर्थात हे इंद्र त्वम् अस्माकम् आश्ववाहनानि च ददातु। तथा च युद्धे अस्माकं रक्षसु। वयं स्तोत्रमाध्यमेन भवतां स्तुतिं कुर्मः। तथा च भवान् एकस्मिन् समये अरज्यौ इत्युक्ते
दर्भि नामक ऋषेः रज्जुवर्णितबन्धकारागारे तस्य रक्षां कृतवन्तः। तथा च तदर्थं वयं स्थितिं कुर्मः। तथा च सुखेन वयं सर्वे सुखेन सर्वैरुपसरणीयः इति भवामः इति अस्मिन् मन्त्रे इन्द्रस्य वर्णनम् अस्ति। अग्रे मन्त्रं पठामः। हरिः ओम विश्वेदनुरोधना अस्य पौस्यं ददुरश्मै दधिरे कृत्नवेधनम् षष्ठस्तभ्ना विष्टिरं पञ्चसन्दृशः परिपरो अभवसासयुक्त्यः। पुनः वशामः। विश्वेदनुरोधनायस्य पौष्यं ददुरश्मै दधिरे कृत्नवेधनम् षष्ठभ्नाविष्टरः पञ्चसन्दृशः परिपरो अभवसासयुक्त्यः। अस्य पदपाठं पश्यामश्चेत् विश्वा इत अनुरोधनाः अस्य पौष्यं ददुः अस्मै दधिरे कृत्नवेधनम् यष्षष्ट अस्तभना विस्तिरः पंच समदृशः परिपरः अभवः सः अशि उक्त्यः। विश्वेत् इत्युक्ते सर्वा एव रोधनाः रोदनस्य नद्यः अस्य इन्द्रं पौष्यम् इत्युक्ते सर्वे नद्याः इन्द्रस्य वरस्य अनुवर्तनं करोति। पुंसो भाव इति पौष्यम् अर्थात इंद्रः वीर्यवान् असि अनु तद्वर्तनीयं मन्यन्ते। अस्मै इन्द्राय ददुः किं हविर्लक्षणम् अन्नं यजमानाः प्रयच्छन्ति। कस्य कृते? इन्द्रस्य कृते हविरादि अन्नं ददाति। किंच कृत्नवे कृत्नवे इत्युक्ते कर्मणां कर्त्रे इंद्राय धनं दधिरे सर्वे जना धारयन्ति। अर्थात यह कर्मं करोति स इन्द्रः तस्य कृते धन इत्यादिकं तेन माध्यमेन इन्द्रस्य कृते हवि ददाति स। तथा च अस्य वर्णनं कुत्र अस्ति? इन्द्राय द्याव औषधीरुतापो रयिं रक्षन्ति जीरयो वनानि। विष्टिर इत्युक्ते कः? विस्तीर्ण अर्थात षट् संख्यकाः ऊर्विः। ऊर्वि इत्युक्ते द्यौ। ताश्च द्यौश्च पृथिवी चाहश्च रात्रिश्च औषधयश्च इत्यादि रूपेण हे इंद्र त्वं द्यौ पृथिवी औषधि रात्रि दिन इत्यादि सर्वेषु कालेषु अस्माकं रक्षितवान्। ताम् अस्थवनाः इत्युक्ते त्वं नियतवान् असि। सन्दृश इत्युक्ते किं? सन्दृश इत्युक्ते सम्यक् पश्यन्ति इति सन्दृशः। कः? जनाः यत् सम्यक् पश्यन्ति दृश्यन्ति च तस्य कृते। पंच सन्दृशः पंच जनान् परिसर्वतः नरः इति अर्थात पंच जनान् सदृशं ये जनाः ते सम्यक् पश्यन्ति। तथा च सर्वतः परः पालयिता अभव। तथा च त्वं कथमस्ति? त्वम् एकस्मिन् समये पंच जनानां पालयितारः असि। तेन कारणेन वयं भवतां स्तुतिं कुर्मः इति अस्मिन् मन्त्रस्य सारांशमस्ति। अग्रे मन्त्रं पठामः। हरिः ओम सुप्नवाचनं तव वीरवीर्यं यदेकेन क्रतुना विन्दसे वसु
जातुरिष्ठस्य प्रवः सहस्वतो या चकर्तसेत्वविश्वासयुक्त्यः सुप्रवाचनं तव वीर्यं यदि केन क्रतुना विन्दसे वसु जातुरिष्ठस्य प्रवः सहस्वतो या चकर्थसेत्विश्वासयुक्त्यः। अस्य पदपाठं पश्यामः। सुप्रवाचनं तव वीरवीर्यं यत् एकेन क्रतुना विन्दसे वसु जातुस्थिरस्य प्रवयः सहस्वतः या चकरत सा इंद्रः विश्वा असि उक्त्यः। हे इंद्र त्वं कथमस्ति? वीर बलवान। हे इंद्र तव वीर्यं सामर्थ्यं सुप्रवाचनं सुष्ठुं प्रवचनीयम्। अर्थात हे इंद्र त्वं बलवान असि, वीर्यवान असि, सामर्थ्यवान असि, तथा च सर्वे श्लाघनीया इत्युक्ते सर्वे जनाः भवतां स्तुतिं कुर्वन्ति। किं तत्? एकेन कृतुना कर्मणा वसु विन्दसे तॄणां धनं लभसे। अर्थात भवान् एकस्मिन् एव समये अनेकानां शत्रूणां वधं कर्तुं समर्थः असि। अतः भवतां वयं स्तुतिं कुर्मः। तथा च एतन्नाम काश्चित् तस्य वयः अन्नम् आप्रदः इत्युक्ते यद्वा जातुस्थिरस्य, जातु इत्युक्ते कदाचित् सर्वथा, स्थिरस्य सहस्वतः बलवतो यागादेः कर्मणः संबंधी वयं हविर्लक्षणम् अन्नं च प्रविन्दसे इति। अर्थात हे इंद्र त्वं सर्वदा स्थिरस्य सहस्वतः बलवतः यागादेः कर्मेषु भवतां कृते हवि इत्यादिकं वयं ददामः। यानि मान्यानि इत्युक्ते यानि मान्यानि विश्वा सर्वाणि कर्माणि चकर्त कृतवान् असि। हे इंद्र त्वं विश्वस्य सर्वस्मिन् कार्येषु अग्रण्यः तथा च सर्वेषु कार्येषु कृतवान्। तत् स्वरूपेण तादृशस्त्वम् उक्त्यः सर्वैः प्रशंसनीयो भवसि। हे इंद्र त्वं तादृशमसि, तेन कारणेन त्वं सर्वैः प्रशंसनीयः असि। हे इंद्र त्वं बलवान् असि, तेन कारणेन त्वं कर्मेषु कर्ममाध्यमेन शत्रूणां विजयितारः। एतदर्थं वयं भवतां कृते हवि अन्नादिकं ददामि। तथा च तेन माध्यमेन भवान् विश्वानि सर्वाणि कर्माणि कृतवान् अस्ति। अतः भवान् प्रशंसनीयमसि। अग्रिम मंत्रं पठामः। हरिः ओम् अरमयः सरपस्तारयः कं तूर्वीतये च वायव्या च श्रुतिं नीचा सन्तु मुदनयः पराव्रज प्रान्धं श्रोणं स्वयं सासयुक्त्यः। अरमयः सरपस्तारया कं तूर्वीतये च वायव्याय च श्रुतिं नीचा सन्तमुदनयः पराव्रजं प्रान्धं श्रोणं स्वयं सासयुक्त्यः। अस्य पदपाठं पश्यामः। अरभयः सरपसः ताराय कं तूर्वीतये च वैयाय च श्रुतिं नीचाः सन्तम् उत अनयः पराव्रजं प्रअन्धं श्रवणं श्रवयन् असि उक्त्यः। हे इंद्र सरपशः इत्युक्ते शरणमपः कर्मयासां सा सरपशः।
ता अपः कं सुखेन ताराय तारणाय अभय अक्रीडाय च किंच तूर्वीतये सुवितये इत्युक्ते किं तूर्वीति नाम कश्चित् ऋषिः तूर्वी इत्युक्ते कश्चित् ऋषिः तस्मै वध्याय बद्ध्यो इत्युक्ते बद्ध्यो कश्चित् तस्मै ताभ्यां श्रुतिसारणं प्रत्यमयः तौ हि जलपूर्णां महानदीं दृष्ट्वा तरितुं सामर्थ्यवानसि तौ च त्वया तारितौ हे इंद्रा तौ च त्वया कया तुर्विति नाम ऋषि तारितौ पराव्रजम् इत्यस्य को अर्थः परितः पापानि दृणक्ति दहति इति परावाक् कश्चित् ऋषिः पराव्रजम् इत्युक्ते कश्चित् ऋषिः तस्य नाम किं तो परितः पापानि दृणक्ति दहति सा परावृक् इति ऋषिः तप्सुमग्नं कः ऋषिः तथा च नीचा नीचं सन्तम् उदनयः इत्युक्ते तस्य कश्चित् नृपः ऊर्ध्वं नीतवान् अस्ति किञ्च अन्धः शन्तश्रोणः पङ्गुसन्तं चक्षुर्दानात् पङ्गुकर्णच्च आनयः किं कुर्वन् प्रकर्षेण श्रवयन् आत्मानं कीर्तिमन्तं कुर्वन् कः उदनयः इति अर्थात हे इंद्र त्वं बलशाली असि गतिशाली असि तथा च त्वं जलस्य स्वामी असि अतः वयं भवतां कृते स्तुतिं कुर्मः। हरि ओम अस्मभ्यं तद्वशो दानाय राधः समर्थयस्व बहुते वसव्यम् इन्नयच्चिन्नं त्वस्या अनुद्युन् बृहद्वदेम विदथे सुवीराः अस्मभ्यं तद्वसो दानाय राधः समर्थयस्व बाहुते वसव्यम् इंद्रं यच्चित्रं स्वसा अनुद्युन् बृहद्वदेम विदथे सुवीराः। अस्य पदपाठं पठामः। अस्मभ्यं तत्वसो इति दानाय राधः क्षम अर्थयस्व बहुते वसव्यम् इंद्र यत् चित्रं सर्वस्याः अनुद्यून् बृहद्वदेम विदथे सुवीराः। अस्य भाष्यं पठामः। वसो सर्वस्य वासक वसुमन्वा हे इंद्र स्तोत्रभ्य अस्मभ्यं तत्रादः धनं दानाय धनं कथं धनं भोगाय सामर्थ्याय च देहि अस्मान् संगमे इत्यर्थः ते तव तत् बहुप्रभाभूत सभ्यं वस्यव इत्युक्ते वसभ्यं तादृशं प्रभूतं धनमस्ति खलु अर्थात अस्माकं कृते धनं ददातु। चित्र इत्युक्ते चयनीयं यद्धनम् अनुद्यून् अन्वहं चयनीयं धनं ददातु। सर्वस्याः इत्युक्ते भोग्यमिक्षे इत्युक्ते सुवीराः सुवीराः इत्युक्ते कल्याण जनपौत्राः सन्तो वयं विदथे अस्मिन् यज्ञे बृहत् प्रभूतं शस्त्रादिकं वाक्यं वदेमः। हे इंद्र त्वं सर्वेषां कृते निवासदाता धनदाता तथा च वृष्टि इत्यादिकं ददातु। तस्य कृते अहं भवतां कृते हवि आदिकं ददामि तथा च तस्य प्रभावेन वयं
सुवीराः इत्युक्ते कल्याण बलवान् तथा च पौत्रपौत्रादिकं प्राप्नुमः इति अस्मिन् सूक्ते इन्द्रस्य कृते प्रार्थयति।